श्रीहरे नमः श्रीमन्नारायणीयं दशकमुपत्यञ्ज सुग्रीवसख्यं मुदल् रामायणकथा नीतस्सुग्रीवमैत्रीं तदनु हनुमता बुन्दुभेः कायमुच्चैः क्षित्वाङ्गुष्ठेन भूयो विलविधयुगवल्पत्रिणा सप्त सालान् हत्वा सुग्रीवखादौ वेला मनषी विरहतरणितस्त्वं मदङ्गाश्रमान्दे सुग्रीवेणानुजोत्या सभयमभियता व्यूहितां वाहिनिन्दां वृक्षाणां वीक्ष्य दिक्षुद्रुतमधयिता मार्गे मार्गे ममागे तभिरदा प्रियासप्रयासैः त्वद्वार्ता कर्नोद्यत्करु दुर्जव संवादि संवादि वाक्यक्रोतीर्नर्नोऽधिनन्दन्नगरि जनगजाम् वीक्ष्य गत्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षपणचणरण ोडसन्धोदशास्यं दृष्ट्वा पृष्ट्वा च लङ्ा झुटिति स हनुमान् मौल्यरत्नं ददौ ते त्वं सुग्रीवां ददाति प्रवरत् कपि चक्र चक्रो विक्रम्य पारे जलधिनिचरेन्द्रानुजा श्रीयमाणा त्वप्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्यदोष प्रास्ताग्नेयस्त्र तेजस्र सुगधिगिरा लब्धवान् मध्यमागम् किशैराशालो वारत गिरिनिगतैः सेतुमाता शिलाशालशस्त्रैः स्वसैन्यैः व्याकुपं सानुजस्त्वं समरभुवि परं विक्रमं शक्रचेत्र वेदान्नगास्त्रबद्ध पदकपतिगरुन्मारुदैर्मोचितो शक्ति शक्तिप्रतिनिगुर्वादजानीदशैलघ्राणाय प्राणानुवेदोऽश्लाभिदं मायाक्षोभेषु वैभीषणवलहृदस्तम्भनकुम्भकर्णं सम्प्रातं कम्विदोमीतलमखिलचमो भक्षिणं व्यक्षिमोऽ गृह्णन् जम्भारिसंवेशित त्यथ कवचो रावणेनाभिरुद्धिन् ब्रह्मास्त्रेणास्य विन्धिन् जलतरिमबलावं निशुद्धां प्रगणन् देवश्रेणेवरोज्जीवित समरमृतै दे रक्षतैरक्षसङ्घैर्लङ्गापत्रा च साकं निजनगरमगाह सप्रियः पुष्पकेणा प्रेतो दिव्याभिषेकैरयुतसमधिकान् वल्सरान् पर्यरंसीत् मैथिल्यां पापवाचा शिवशिव किलतां गर्भिणीमभ्यहासीत् शत्रुघ्नेनार्दयित्वा लवणनिषीयरं रादय शूद्रपाशम् तावत् वात्मीति गेहे तव सतिरुपासूत सीतासुतौते वात्मीकेस्तु सुतो मधुरगते राज्ञया यज्ञवाणे सीतां तु यातुकामे श्रीमविषदसौ त्वं च कालार्थितो भोः हेतो सौमित्रिखाति स्वयमधसर निःशेषविद्य साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् सोऽयं मर्त्याव खलु नियजम् विशेषार्तिर्निरा धर्माति सत्या नोते स्वात्मानुभूते त्वमु तव मनसो विक्रिया चक्रपाणि सत्वं सत्वयमोते